नारायणाय विद्महे वासुदेवाय धीमहि तन्मा विष्णुप्रचोदयात् दशकम् इव नरसिंहावतारं स्तम्भे घट्टयतो हिरण्यकशिपो कर्णौ जगदण्डकुण्डकुहरो घोरस्तवा भूद्रव श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्ब कश्चन सम्पपात चलितोऽप्यं दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणि स्तम्भद सम्भूतं न मृगात्मगं न मनुजाकारं वपुस्ते विभो किं किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूर्जधवळाग्ररोमविकसद्वर्ष्मा समाजृम्भधा तप्तस्वर्णसवर्णखूर्णदधिरूक्षाक्षं षडाकेसरप्रोत्कम्बप्रनिकुम्बिदाम्बरमहो जीयातवेदं वपुः ्याप्तमहादरी सखमुखं घड्गोग्रवल्गन् महाजिह्वा नर्गमदृश्यमानसु महादंष्ट्रायुगोडामरम् उत्सर्पद्वलिभङ्गभीषणहनुं ह्रस्वस्तमीयस्तरग्रीवं पीवरदोषदोत्कद नख क्रूरांशुदूरोल्बणुं व्योमो लङ्घि स्पर्धालुप्रकरं नमामि भवदस्तन्नारसिंहं वपु नूनं विष्णुरयं निहम्यमुमिति भ्राम्यत् कदाभीषणं दैत्येन्द्रं समुपाद्रवन्दमधृधा दोर्भ्यां पृथुभ्या ममु वीरो नर्गलिदोधघ्गफलगो गृह्णन् विजित्रश्रमान् व्यावृण्वन् पुनरापपाद भुवनग्रासुद्यतं त्वामहो ्राम्यन्दं दिदिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्यं जवात् द्वारे धोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भरगळद्रक्ताम्बुबद्धोत्सवं पायं पायमुदैरयो बहु जगत्संहारिसिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणिं प्रत्युत्पत्त्य समस्तदैत्यपडलीं चाखाद्यमाने त्वयि भ्राम्यद्भूमि विकम्बिदाम्बुधिकुलम् व्यालोलशैलोत्करं प्रोत्सर्पत्खजरं चराचरमहो दुस्तामवस्थां दधो तावन् मां सवपाकराळवपुषं घोरान्ध्रमालाधरं त्वां मध्ये सभमिन्धरोषमुषितं दुर्वारगुर्वारवम् अभ्येतुं न शशाको भुवने दूरे स्थिताभिरव सर्वे सर्वविरिञ्जवासवमुख प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधानि निभवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभे शान्दस्त्वं करमस्य मूर्ध्नि समधा स्तोत्रैरथोत्कायतस्तस्याकामधियोपि ते निधवरं लोकाय चानुग्रहम् एवं नाडीधरौद्रचेष्टितविभो श्रीतापनीया विध श्रुत्यन्तस्फुटगीतसर्वमहिमन्नत्यन्तशुद्धा कृते दत्तादृन्निखिलोत्तरं पुनरहो तस्त्वां प्रह्लादप्रिय हि मरुत्पुरपदे सर्वामया